गणेशमणिमालास्तोत्रम्। देवं गिरिवंश्यं गौरीवरपुत्रं लम्बोदरमेकं सर्वार्चितपत्रं सम्बन्धितरुद्रं ग्रीवाणसुमित्रं रक्तं वसनं तं वन्दे गजवक्त्रं। वीरं हि वरं तं धीरं च दयालुं सिद्धं सुरवन्दं गौरीहरसूनुं स्निग्धं गजमुख्यं शूरं शतभानुं शून्यं ज्वलमानं वन्देऽनुसुरूपं। सौम्यं श्रुतिमूलं दिव्यं दृढजालं शुद्धं बहुहस्तं सर्वं युतशूलं धन्यं जनपालं सम्मोदनशीलं बालं समकालं वन्दे मणिमालम्। दूर्वार्चितबिम्बं सिद्धिप्रदमीशं रम्यं रसनाग्रं गुप्तं गजकर्णं विश्वेश्वरवन्दं वेदान्तविदग्धं तं मोदकहस्तं वन्दे रदहस्तं। शृण्वन्नधिकुर्वन् लोकः प्रिययुक्तो ध्यायन् च गणेशं भक्त्या हृदयेन प्राप्नोति च सर्वं स्वं मानमतुल्यं दिव्यं च शरीरं राज्यं च सुभिक्षम्।